ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे अलब्ध्वातिशयं यस्माद् व्यावृत्तास्तमबाधयः गरीयसे नमस्तस्मा अविद्याग्रन्थिभेदिने। एकोननवतितमस्य श्लोकस्य सम्बन्धः यच्चोक्तं विश्वासो नान्यतोऽस्ति नः इति तदपि निद्रातुरचेतसा त्वया स्वप्नायमानेन प्रलपितं किं कारणं न हि वयं प्रमाणबलेन ऐकात्म्यं प्रतिपद्यामहे ऐकात्म्यस्य स्वत एव अनुभवमात्रात्मकत्वात् अतः एव सर्वप्रमाणावतारासंभवं वक्ष्यति। प्रमाणव्यवस्थायाश्च अनुभवमात्राश्रयत्वात् अतः आह वाक्यैकगम्यं यद्वस्तु नान्यस्मात्तत्र विश्वसेत् नाप्रमेये स्वतः सिद्धे विश्वासः कथमात्मनि। पूर्वपक्षिणा उदीरितमासीत् विश्वासो नान्यतोऽस्ति नः इति। अस्यैवाध्यायस्य 15 श्लोकः यत्नतो वीक्ष्यमाणोऽपि विधिं ज्ञानस्य न क्वचित् श्रुतौ स्मृतौ वा पश्यामि विश्वासो नान्यतोऽस्ति नः इति। श्रुतौ वा स्मृतौ वा विधिर्नास्ति, ऐकात्म्यविषये विधिर्नास्ति। तस्मात् तत्र शास्त्रं प्रमाणं नास्ति, विधिरूपं किञ्चित् प्रमाणं तत्र नास्ति। आत्मविषये यदि विधिरूपं प्रमाणं नास्ति चेत् अस्माकं तत्र विश्वासः एव न भवति। यत्किञ्चित् शास्त्रप्रमाणगम्यं विधिगम्यं तत्रैवास्माकं विश्वासः। यत् शास्त्रे विहितं वर्तते तदेवास्माभिरङ्गीक्रियते, तत्रैवास्माभिर्विश्वस्यते। यत्र विधिर्नास्ति तत्र अस्माकं विश्वासो नास्ति, तत्र प्रमाणमेव नास्ति, तदप्रामाणिकम् इत्यतः तत्र अस्माकं विश्वासो नास्ति इति पूर्वपक्षिणा उदीरितमासीत्। तत्र सिद्धान्ती एवं ब्रूते, तदपि निद्रातुरचेतसा त्वया स्वप्नायमानेन प्रलपितं। तदपि त्वया पूर्वपक्षिणा निद्रातुरचेतसा स्वप्नायमानेन प्रलपितं। निद्रायां यथा कश्चन स्वप्नं पश्यन् किञ्चित् जल्पति,
निद्रातुरः निद्राग्रस्तः तथैव भवतापि अज्ञानेन प्रलपितम् इत्यभिप्रायः। अज्ञस्य प्रलपितम् एतत् इत्यभिप्रायः। इत्युक्ते तन्न साधु इति, तन्न सत्यं, विधिरूपं प्रमाणं नास्ति चेत् आत्मनि अस्माकं विश्वासो न जायते इत्येतत् न सुष्ठूक्तम्। किं कारणं, किमर्थं तन्न सम्यक्, किमर्थमेतद्वचनं न साधीयः इति चेत् सिद्धान्ती ब्रूते न हि वयं प्रमाणबलेन ऐकात्म्यं प्रतिपद्यामहे। ऐकात्म्यम् अस्माभिः प्रमाणबलेन न प्रतिपद्यते, न ज्ञायते। कुतः? ऐकात्म्यस्य स्वतः एव अनुभवमात्रात्मकत्वात्। ऐकात्म्यम् इत्युक्ते आत्मनः स्वरूपं। तदात्मनः स्वरूपं स्वतः एव अनुभवरूपं वर्तते, चैतन्यस्वरूपं वर्तते। चैतन्यस्वरूपं सत् तत् स्वतः एव सिद्धं भवति इति कृत्वा तत्र किमपि प्रमाणं नापेक्ष्यते। आत्मनः स्वरूपे किमपि प्रमाणं न अपेक्ष्यते। तत्तु प्रमाणं विनैव सिद्धं भवति इति कृत्वा प्रमाणं नास्ति चेत् तत्रास्माकं विश्वासो न भवतीति यत्त्वया उच्यते तत्तु अज्ञानेनोच्यते। अतएव सर्वप्रमाणावतारासंभवं वक्ष्यति। अतः एव अग्रे अस्मिन्नेव ग्रन्थे ग्रन्थकृत् सर्वप्रमाणावतार असंभवं वक्ष्यति। ऐकात्म्ये आत्मनः स्वरूपे किञ्चिदपि प्रमाणं न व्याप्नोति इत्येतदग्रे वक्ष्यति। तत्तु कस्यचिदपि प्रमाणस्य विषयो न भवति वस्तुतः। इत्युक्ते प्रमाणेन प्रकाश्यं न भवति, किन्तु तत् स्वतः सिद्धं। कुतः स्वतः सिद्धम् इति चेत् अनुभवरूपत्वात् स्वतः सिद्धम्। अनुभवरूपत्वादेव प्रमाणविषयो न भवति। कुतः प्रमाणविषयो न भवति इत्युक्ते प्रमाणव्यवस्थायाश्च अनुभवमात्राश्रयत्वात्। प्रमाणव्यवस्था अनुभवम् आश्रित्य वर्तते। आदौ अनुभवः, ततः परं प्रमाणप्रमेयव्यवहारः। प्रमाणप्रमेयव्यवहारादूर्ध्वम् अनुभवः इति न। यदि प्रमाणस्यापि साक्षिभूतः प्रकाशकः आत्मा नास्ति तर्हि तत्र प्रमाणम् एव न प्रवर्तेत। तस्मात् प्रमाणव्यवस्थायाः अनुभवमात्राश्रयत्वात्। प्रमाणव्यवस्था अनुभवम् आश्रित्य तिष्ठति। अनुभवः प्रमाणम् आश्रित्य न तिष्ठति।
अनुभवः इत्युक्ते चैतन्यं, स्वरूपचैतन्यं प्रमाणम् आश्रित्य न तिष्ठति, किन्तु प्रमाणम् एव अनुभवम् अपेक्षते, चैतन्यम् अपेक्षते। तस्मात् प्रमाणात् पूर्वमेव अनुभवः इत्युक्ते चैतन्यं सिद्धं भवति। तस्मात् अनुभवे एव चैतन्ये एव प्रमाणं नापेक्षते। अत आह तस्मात् सिद्धान्ती ब्रूते ग्रन्थकृद्ब्रूते वाक्यैकगम्यं यद्वस्तु नान्यस्मात् तत्र विश्वसेत् नाप्रमेये स्वतः सिद्धे विश्वासः कथमात्मनि इति। तत्र अन्वयः यद्वस्तु वाक्यैकगम्यं भवति तत्र अन्यस्मात् न विश्वसेत् विरामः, अप्रमेये स्वतः सिद्धे आत्मनि कथं न विश्वासः प्रश्नः। यद्वस्तु वाक्यैकगम्यं भवति, यथा स्वर्गादयः स्वर्गादयो लोकाः अन्यैः प्रमाणैः नावगम्यन्ते, तद्वाक्यैकगम्यं भवति। यत्किञ्चित् वाक्यैकगम्यं वर्तते अन्यैः प्रमाणैः न गम्यते, तत्र अन्यस्मात् न विश्वसेत्। तत्र अन्यस्मात् प्रमाणात् इत्युक्ते वाक्यादन्यतः प्रमाणात् न विश्वसेत्, तत्र विश्वासः न कर्तुं शक्यते। यदि शास्त्रं न वक्ति स्वर्गः अस्ति इति, अन्यः कश्चिद् वदति अथवा कश्चित् स्वप्ने पश्यति स्वर्गः नाम कश्चन लोकः अस्ति इति, केनचित् स्वप्ने दृष्टं वर्तते, तदा विश्वासः भवेद्वा? विश्वासो न भवेत्। कुतः इत्युक्ते यत् शास्त्रैकगम्यं वस्तु तत्र शास्त्रमेव प्रमाणं भवति। तत्र अन्येन किञ्चित् प्रमाणेन वा भ्रान्त्या वा तत्र विश्वासः न भवितुमर्हति। तत् स्वर्गादौ तु तत् सत्यं, यत् परोक्षं वर्तते शास्त्रैकगम्यं वर्तते तत्र इदं वचनं सत्यम्, अन्यतः अस्माकं विश्वासो न भवितुमर्हति। शास्त्रवाक्यम् अन्तरेण अस्माकं विश्वासो न भवितुमर्हति इति। किन्तु यत् अप्रमेयः वर्तते, यः आत्मा अप्रमेयः स्वतः सिद्धो वर्तते, तत्र वाक्यैकगम्यत्वं नास्ति। अप्रमेये स्वतः सिद्धे आत्मनि आत्मा अप्रमेयो भवति, कस्यचिदपि प्रमाणस्य विषयो न भवति। इत्युक्ते केनचिदपि प्रमाणेन प्रकाश्यो न भवति आत्मा। यदि प्रमाणेन आत्मा न प्रकाश्यते तर्हि केन प्रकाश्यते इति चेत् स्वतः सिद्धः आत्मा स्वतः सिद्धो भवति। तत्र आत्मनः प्रकाशने अन्यस्य कस्यचित् अपेक्षा एव नास्ति। प्रकाशान्तरं वा प्रमाणान्तरं वा नापेक्ष्यते।
तादृशे आत्मनि कथं न विश्वासः भवितुमर्हति। तत्र अविश्वासः कस्यचिदपि भवितुं नार्हति। कुतः? आत्मा स्वतः सिद्धः। यदि कस्यचित् शंका अपि वर्तते, सा शंका अपि कथं सिद्ध्यति? आत्मनः सिद्धेरेव सिद्ध्यति खलु। आत्मा नास्ति चेत् आत्मा अस्ति वा न वा इति शंका अपि न प्रकाशपथं यायात्। तस्मात् तत्र कस्यचित् शंका न भवितुमर्हति, आत्मा अस्ति वा न वा इति। तस्मात् आत्मनः स्वरूपं प्रमाणं नापेक्षते इत्यभिप्रायः। प्रमाणं नास्ति चेदपि वस्तुतः शास्त्रं वदति आत्मा अस्ति इति। यद्यपि शास्त्रं तथा न वदति, शास्त्रं प्रमाणं नास्ति इत्यभ्युपेत्य इदमुच्यते। तत्र शास्त्रे विधिरूपं किञ्चित् प्रमाणं नास्ति इति पूर्वपक्षिणा उक्तमासीत्। वस्तुतः पूर्वपक्षिणः मते विधयः एव प्रमाणानि भवन्ति। कुर्यात् इत्यादयः विधयः एव प्रमाणानि भवन्ति। वस्तुतत्त्वबोधकं वाक्यं प्रमाणं न भवति। भूतार्थविषयकं वाक्यं पूर्वपक्षिणः मते प्रमाणं न भवति। तस्मात् पूर्वपक्षिणा तथोक्तमासीत्। तत्र आत्मनि विधिर्नास्ति, विधिर्नास्ति चेत् प्रमाणं नास्ति इत्यायाति। तन्मते विधिः नास्ति चेत् प्रमाणमपि नास्ति। प्रमाणं नास्ति चेत् अस्माकं विश्वासो न भवति इति पूर्वपक्षिणः अभिप्रायः आसीत्। तस्य उत्तरमिदम् अस्माभिः अभ्युपेत्योच्यते। शास्त्रं प्रमाणं नास्ति इत्यभ्युपेत्य एवमुच्यते। यद्यपि प्रमाणं नास्ति तथापि आत्मनि विश्वासो न भवति इति वक्तुं न शक्यते। कुतः? आत्मा स्वतः सिद्धः। येन आत्मना प्रमाणानि अपि सिद्ध्यन्ति तस्मिन्नात्मनि कस्यचिद् अविश्वासो न भवितुमर्हति इत्यभिप्रायः। अग्रिमस्य श्लोकस्य सम्बन्धः यदप्युक्तम् अन्तरेण विधिम् इति तदपि अबुद्धिपूर्वकम् इव नः प्रतिभाति। यस्मात् कालान्तरफलदायिषु कर्मसु एतद्घटते। आत्मलाभकाले एव फलदायिनी तु आत्मज्ञाने नैतत्समञ्जसम् इत्याह। यदपि पूर्वपक्षिणा उक्तमासीत् षोडशे श्लोके प्रथमस्य अध्यायस्य षोडशः श्लोकः तत्र अंतरेण विधिं मोहात् यः कुर्यात् सांपरायिकं न तत्स्यादुपकाराय भस्मनीव हुतं हविः इति। यः विधिम् अंतरेण सांपरायिकं किंचित् कुर्यात्। सांपरायिकम् इत्युक्ते परलोकप्रयोजनवत् किंचित् साधनम्। तादृशं किंचित् साधनं यः करोति विधिं विना एव सः तस्य प्रयत्नः
व्यर्थो भवति। भस्मनीव हुतं हविः, यथा भस्मनी हुतं हविः व्यर्थं भवति। हविः कुत्र होतव्यम् इति चेत् अग्नौ होतव्यं भवति। हविः अग्नौ होतव्यः, अग्नौ हूयते। ब्रह्माग्नौ ब्रह्मणा हुतम् इति, अग्नावेव हविः हूयते। तत्र अग्निर्नास्ति, भस्म एव वर्तते। तत्र हविर्हूयते चेत् तस्य फलं नास्ति। तथैव यदि कस्मिंश्चित् साधने विधिर्वर्तते, किंचित् साधनं विहितं वर्तते इति कृत्वा यदि कश्चन तत्साधनं करोति चेत् तस्य प्रयोजनं स्यात्। यत् साधनं शास्त्रेण न विहितं तादृशं साधनं यदि केनचित् क्रियते तस्य प्रयोजनं न भवति, निष्फलं स्यात्। यथा इदानीन्तने काले केचन अनधिकारिणः अपि कर्माणि कुर्वन्ति। शास्त्रोक्तरीत्या यस्मिन् कर्मणि अधिकारो वर्तते तेन तत्कर्म अनुष्ठेयम्। यथा ब्राह्मणस्य बृहस्पतिसवे अधिकारो वर्तते इति कृत्वा तेन तत्कर्म अनुष्ठेयं भवति। क्षत्रियस्य राजसूये अधिकारो वर्तते इति तत्कर्म तेन अनुष्ठेयं भवति। यदि कश्चन ब्राह्मणः ब्रूते अहं राजसूयमनुतिष्ठामि इति ब्राह्मणः ब्रूते, तस्य प्रयोजनं न स्यात्, निष्फलं भवेत्। तथैव आधुनिकाः बहवो जनाः वदन्ति एतत् कर्म अनेनैव किमर्थमनुष्ठेयम्, अहमपि एतत् कर्म अनुतिष्ठामि, इमं मन्त्रम् अहमपि पठामि इति बहवो जनाः आधुनिकाः कुर्वन्ति। किन्तु तत्र विधिर्नास्ति, तस्य कृते विहितं नास्ति। विहितं नास्ति चेत् तस्य फलमपि न जायेत। एतत् अदृष्टफलविषये एतत् सत्यं वर्तते। यद् न विहितं, यादृशं कर्म न विहितं तादृशं कर्म क्रियते चेत् तस्य फलं न भवति। एतत् अदृष्टफलविषये सत्यं वर्तते। किन्तु यदृष्टफलं कर्म, यदृष्टफलं साधनं वर्तते तत्र विधिर्नापेक्ष्यते। तत्र विधिम् अन्तरेणापि प्रवर्तते चेत् तस्य फलं तु दृश्यते एव। कुतः इति चेत् तादृशं कर्म, तादृशं साधनम् अन्वयव्यतिरेकसिद्धं भवति, तद्विधिसिद्धं न भवति। यथा भोजनं क्षुन्निवारकं भवति इत्यत्र विधिर्नापेक्ष्यते। बुभुक्षितः भोजनं कुर्यात् इति विधिर्वर्तते वा? विधिर्नास्ति। एवं सत्यपि भोजनं क्षुधां निवारयति इति अस्माभिः कथं ज्ञातम्? अन्वयव्यतिरेकाभ्यां ज्ञातं वर्तते। यदा भोजनं क्रियते तदा क्षुधा निवर्तते। यदि भोजनं न क्रियते कदाचित् तर्हि क्षुधा न निवर्तते।
इत्येतत् अन्वयव्यतिरेकाभ्याम् अस्माभिर्निश्चितं भवति। कुतः इति चेत् भोजनस्य फलं दृष्टं भवति, तत् अदृष्टं न भवति। तस्मात् तत्र विधिर्नापेक्ष्यते। तथैव ज्ञानम् अनर्थं निवारयति इत्यत्र विधिर्नापेक्ष्यते। ज्ञानम् अनर्थं निवारयति इत्येतदपि अस्माभिः अन्वयव्यतिरेकाभ्यां निश्चेतुं शक्यते। कुतः इति चेत् ज्ञानं दृष्टफलकं भवति। ज्ञानेन या अनर्थनिवृत्तिर्जायते तद्दृष्टफलं भवति, न तु अदृष्टफलं। यथा रज्जुज्ञाने सति सर्पभ्रान्तिर्निवर्तते। यदा सर्पभ्रान्तिर्निवर्तते तदैव सर्पकृतं भयमपि निवर्तते। सर्पादुत्पन्नं भयम् अपि तदैव निवर्तते इत्येतत् अन्वयव्यतिरेकाभ्याम् अस्माभिर्निश्चेतुं शक्यते। तस्मात् दृष्टफलके साधने विधिर्नापेक्ष्यते। तस्मात् यत्पूर्वपक्षिणा उक्तमासीत् यः अन्तरेण विधिं प्रवर्तते तस्य प्रवृत्तिः निष्फला भवति इति तन्न सत्यं। तद् अदृष्टविषये सत्यं वर्तते, किन्तु दृष्टफलविषये तत् सत्यं नास्ति। तदेवोच्यते यदप्युक्तम् अन्तरेण विधिम् इति तदपि अबुद्धिपूर्वकम् इव नः प्रतिभाति। तदपि इत्युक्ते पूर्वपक्षिणः एतद्वचनम् अपि अन्तरेण विधिम् इत्यादि अपि नः अस्माकम् अबुद्धिपूर्वकम् इव प्रतिभाति। अबुद्धिपूर्वकं वचनम् इव प्रतीयते अस्माकम्। एतत् पूर्वपक्षिणः वचनम् अस्माकं मते अबुद्धिपूर्वकम् एव भवति, अज्ञानपूर्वकमेव भवति। कुतः? यस्मात् कालान्तरफलदायिषु कर्मसु एतद्घटते। यत्कर्म कालान्तरे फलं प्रयच्छति, यथा अग्निहोत्रादिकं कर्म इदानीमेव फलं न प्रयच्छति, तत्काले एव फलं न प्रयच्छति, किन्तु कालान्तरे मरणादूर्ध्वं परलोके एव फलं प्रयच्छति। तादृशेषु कर्मसु एतद्घटते। एतद्घटते इत्युक्ते यत्पूर्वपक्षिणा उक्तं तत् घटते, तद्युज्यते, तत् सम्यगेव वर्तते। तत्र विधिं विना एव कश्चित् तादृशं कर्म अनुतिष्ठति चेत् तस्य फलं न प्राप्येत, तस्य प्रयत्नः व्यर्थः स्यात्। किन्तु आत्मलाभकाले एव फलदायिनिति आत्मज्ञाने नैतत्समञ्जसम् इत्याह। यत् आत्मज्ञानं वर्तते तत् आत्मलाभकाले एव फलदायी भवति। यदा आत्मलाभो भवति, आत्मलाभः इत्युक्ते आत्मज्ञानमेव, अत्र ज्ञानमेव लाभः। अहं ब्रह्म अस्मि इति ज्ञानमेव आत्मलाभः। ज्ञानादन्यः कश्चन लाभः अत्र नास्ति। आत्मलाभकाले एव आत्मज्ञानं फलमपि ददाति, फलदायिनी। आत्मज्ञाने आत्मज्ञानं
ज्ञानसमकालम् एव फलं प्रयच्छति। तादृशे आत्मज्ञाने तु एतत् न समञ्जसम्। एतत् यत् पूर्वपक्षिणा अभिहितं तन्न समञ्जसम्, तदत्र न युज्यते, अत्र तथा न भवति। विधिं विना ज्ञानं प्राप्यते चेत् तस्य फलं न भवति इति वक्तुं न शक्यते। कुतः इति चेत् ज्ञानस्य फलम् अदृष्टरूपं न भवति, तद्दृष्टरूपमेव भवति। यदा ज्ञानं प्राप्यते तदैव तस्य फलमपि दृश्यते इति कृत्वा अंतरेण विधिम् इति यत् पूर्वपक्षिणा अभिहितं तन्न अत्र संगच्छते। तदेवोच्यते न समञ्जसम् इत्याह। ज्ञानात् फले ह्यवाप्तेऽस्मिन् प्रत्यक्षे भवघातिनि उपकाराय तन्नेति न न्यायं भाति नो वचः इति। तत्र अन्वयः ज्ञानात् अस्मिन् प्रत्यक्षे भवघातिनि फले अवाप्ते सति तत् उपकाराय न इति वचः नः न्यायं न भाति। ज्ञानात् अस्मिन् प्रत्यक्षे भवघातिनि फले, ज्ञानस्य फलं भवघाति भवति इत्युक्ते संसारनाशकरूपं फलं भवति। संसारनाशः एव तस्य फलम्। संसारनाशरूपं तस्य फलं प्रत्यक्षं भवति। तदेवोक्तम् अस्मिन् प्रत्यक्षे फले इति। अस्मिन् सिद्धान्ती ब्रूते मया अनुभूयमानं वर्तते इदं फलमिति। मया अनुभूयमाने, अस्माभिः ज्ञानिभिः अनुभूयमाने अस्मिन् फले अवाप्ते सति, प्राप्ते सति तत् उपकाराय न इति वचः। ज्ञानस्य फलं ज्ञानम् उपकाराय न भवति, ज्ञानं फलप्रदं न भवति इति पूर्वपक्षिणः यः यद्वचः वर्तते, यद्वचनं वर्तते न न्यायं भाति, तत् न्याय्यं न भाति, तत् साधीयो न भाति, तत् असत्यं वचः इत्यभिप्रायः। अग्रिमस्य श्लोकस्य सम्बन्धः यदपि जैमिनीयं वचनम् उद्घाटयसि तदपि तद्विवक्षापरिज्ञानादेव उद्भाव्यते। किं कारणं यतो न जैमिनेः अयम् अभिप्रायः आम्नायः सर्व एव क्रियार्थ इति। यदि हि अयम् अभिप्रायो भविष्यत् अथातो ब्रह्मजिज्ञासा जन्माद्यस्य यतः इत्येवमादि ब्रह्मवस्तुस्वरूपमात्रयाथात्म्यप्रकाशनपरं गम्भीरन्यायसन्दृब्धं सर्ववेदान्तार्थमीमांसनं श्रीमच्छारीरकं न असूत्रयिष्यत् असूत्रयच्च। तस्मात् जैमिनेरेव अयम् अभिप्रायः यथैव विधिवाक्यानां स्वार्थमात्रे प्रामाण्यम् एवं
ऐकात्म्यवाक्यानाम् अपि अनधिगतवस्तुपरिच्छेदसाम्यात् इति अतः इदम् अभिधीयते। अधिचोदनं य आम्नायः तस्यैव स्यात् क्रियार्थता तत्त्वमस्यादिवाक्यानां ब्रूतः कर्मार्थता कथम् इति। पूर्वं पूर्वपक्षिणा अभिहितमासीत् 17 श्लोके आम्नायस्य क्रियार्थत्वादनर्थक्यमितोऽन्यथा इति साटोपमाहोच्चैः वेदविज्जैमिनिः स्वयम् इति। ज्ञानपरकाणि वेदान्तवाक्यानि स्वतन्त्राणि न सन्ति इति अभिप्रायेण पूर्वपक्षिणा उक्तमासीत्। जैमिनेः वचः आम्नायस्य क्रियार्थत्वादनर्थक्यमतदर्थानाम् इति। आम्नायस्य क्रियार्थत्वात्, आम्नायः इत्युक्ते वेदः, वेदः सर्वोऽपि क्रियार्थो भवति इत्युक्ते सर्वस्यापि वेदस्य कर्मणि एव तात्पर्यं वर्तते। क्रियार्थः इत्युक्ते कर्मणि एव तस्य तात्पर्यम् इत्यभिप्रायः। तस्मात् अतदर्थानाम् आनर्थक्यम् इति। अतदर्थानाम् इति इत्युक्ते अक्रियार्थानां वाक्यानां, यानि वाक्यानि कर्मविधायकानि न भवन्ति तानि वाक्यानि स्वतः अर्थवन्ति न भवन्ति, स्वतः प्रयोजनवन्ति वा तात्पर्यवन्ति वा न भवन्ति इति जैमिनेः सूत्रं वर्तते। आम्नायस्य क्रियार्थत्वादनर्थक्यमतदर्थानाम् इति। तत्पूर्वपक्षिणा उद्धृतमासीत्। तत्र सिद्धान्ती ब्रूते तत्रापि जैमिनेः अभिप्रायः यद्भवता उक्तं तथा नास्ति। यथा भवता अवगतं तथा जैमिनेरभिप्रायो नास्ति। तदेव उच्यते अत्र। यदपि जैमिनीयं वचनम् उद्घाटयसि, सिद्धान्ती पूर्वपक्षिणं ब्रूते त्वं जैमिनीयं वचः उद्घाटयसि। जैमिनेः यद्वचनं वर्तते तत्त्वं स्वाभिलषितस्य सिद्ध्यर्थं वदसि, उपस्थापयसि। तदपि तद्विवक्षा अपरिज्ञानादेव उद्भाव्यते। जैमिनीयं वचः अपि तद्विवक्षा अपरिज्ञानादेव उद्भाव्यते। त्वया जैमिनेः विवक्षा न ज्ञायते। जैमिनेः कः अभिप्रायः इत्येतत् त्वया न ज्ञायते। तस्मादेव त्वया जैमिनेः वचनम् उच्यते, उपस्थाप्यते। स्वपक्षस्थापनार्थं जैमिनेः वचनम् उपस्थाप्यते। किं कारणं कथमेवं वक्तुं शक्यते? पूर्वपक्षिणा जैमिनेः वचनस्य अभिप्रायो न ज्ञातः इति। यतः न जैमिनेः अयम् अभिप्रायः आम्नायः सर्वः एव क्रियार्थः इति। यद्यपि
जैमिनिना उक्तम् आम्नायस्य क्रियार्थत्वादिति, तथापि तस्य वचनस्य अभिप्रायः सर्वः अपि आम्नायः क्रियार्थः एव इति न। किं तर्हि? यः विधिप्रकरणे यानि वाक्यानि सन्ति, कर्मविधिप्रकरणे यानि वाक्यानि सन्ति, तानि सर्वाण्यपि वाक्यानि क्रियार्थानि इति जैमिनेरभिप्रायः। न तु यानि वाक्यानि कर्मप्रकरणे न सन्ति, यथा ब्रह्मप्रतिपादकानि वाक्यानि, आत्मैक्यप्रतिपादकानि वाक्यानि, तान्यपि वाक्यानि क्रियार्थानि एव भवन्तु इति वा, तेषां वाक्यानाम् अनर्थक्यं वर्तते इति वा जैमिनेरभिप्रायो नास्ति। तत् कथम् अवगम्यते इति चेत्, यदि हि अयम् अभिप्रायः अभविष्यत्, अथातो ब्रह्मजिज्ञासा जन्माद्यस्य यतः इत्येवमादि ब्रह्मवस्तुस्वरूपमात्रयाथात्म्यप्रकाशनपरं गम्भीरन्यायसंरब्धं सर्ववेदान्तार्थमीमांसनं श्रीमच्छारीरकं नासूत्रयिष्यत्। यदि जैमिनेः अभिप्रायः अयम् अस्ति, अयम् इत्युक्ते सर्वः अपि आम्नायः क्रियार्थः इति अभिप्रायः जैमिनेः अभविष्यच्चेत्, अथातो ब्रह्मजिज्ञासा इति सूत्रस्य अवकाशः एव न स्यात्। धर्मजिज्ञासया एव वेदविचारस्य कृतत्वात् पृथक्तया अथातो ब्रह्मजिज्ञासा इति सूत्रस्य ब्रह्मजिज्ञासारम्भस्य अपेक्षा एव न भविष्यत्। किन्तु अस्माभिर्दृश्यते जैमिनीयं सूत्रं वर्तते, अथातो धर्मजिज्ञासा इत्यारभ्य जैमिनीयानि सूत्राणि सन्ति। तानि सूत्राणि क्रियाविषयकाणि सन्ति, कर्मविचारं प्रवर्तयन्ति। किन्तु ततः परम् अथातो ब्रह्मजिज्ञासा इति आरभ्य ब्रह्मविचारपराणि सूत्राण्यपि सन्ति। यद्यपि तानि सूत्राणि जैमिनिना न निर्मितानि, तथापि अत्र ग्रन्थकर्ता उभयोरपि सूत्रयोः जैमिनेः एव कर्तृत्वं मन्वानः एवं ब्रूते। वस्तुतः सूत्रयोः कर्तारो भिन्नौ स्तः। जैमिनीसूत्राणां कर्ता जैमिनिर्वर्तते, शारीरकमीमांसस्य कर्ता बादरायणो वर्तते इति कर्तारो भिन्नौ स्तः। तथापि उभयोरप्यभिप्रायः भिन्नो नास्ति, यस्मात् उभौ अपि प्रामाणिकौ स्तः, संप्रदायविदौ स्तः इति कृत्वा तयोरभिप्राये भेदः नास्ति इति मत्वा उभयोरपि सूत्रयोः एककर्तृत्वं विचिन्त्य ग्रन्थकर्ता ग्रन्थकृता एवमुच्यते।
जैमिनिना एव धर्मसूत्रात् पृथक् धर्ममीमांसात् पृथक् ब्रह्ममीमांसा प्रवर्तिता इति। अथातो ब्रह्मजिज्ञासा जन्माद्यस्य यतः इत्येवमादि ब्रह्मवस्तुस्वरूपमात्रयाथात्म्यप्रकाशनपरं गम्भीरन्यायसंदृब्धम् इत्युक्ते गम्भीरन्यायोपबृंहितं गम्भीरन्यायोपेतं वेदान्तार्थमीमांसनं श्रीमच्छारीरकं न असूत्रयिष्यत्। पृथक्तया वेदान्तन्यायमीमांसनं न असूत्रयिष्यत् इत्युक्ते वेदान्तन्यायमीमांसासूत्राणां रचनां न अकरिष्यत्, किन्तु तथा असूत्रयच्च अस्माभिर्दृश्यते, अस्माभिः पठ्यते। पृथक्तया ब्रह्मसूत्राणि सन्ति वेदान्तमीमांसनार्थं वेदान्तार्थमीमांसनार्थम् इत्युक्ते वेदान्तार्थविचारार्थं ब्रह्मसूत्रं पृथक्तया वर्तते इत्येतत् अस्माभिर्ज्ञायते। तस्मात् जैमिनेः पूर्वपक्षिणा उक्तः अभिप्रायः नास्ति इत्येतदवगम्यते। अपि च तस्मात् जैमिनेः एव अयम् अभिप्रायः। जैमिनेः अभिप्रायः कः? यदा जैमिनिना आम्नायस्य क्रियार्थत्वादनर्थक्यमतदर्थानामित्युक्तं तदा तत्र जैमिनेः कः अभिप्रायः इत्येतदुच्यते। यथैव विधिवाक्यानां स्वार्थमात्रे प्रामाण्यम्। तत्र कर्मप्रकरणे यानि विधिवाक्यानि सन्ति तेषां स्वार्थमात्रे प्रामाण्यं वर्तते। एवम् ऐकात्म्यवाक्यानाम् अपि स्वार्थमात्रे प्रामाण्यं वर्तते। यथा अग्निहोत्रं जुहुयात् इत्यस्य विधिवाक्यस्य स्वार्थमात्रे प्रामाण्यं वर्तते, तथैव आत्मैक्यबोधकवाक्यानामपि तत्त्वमसीत्यादिवाक्यानामपि स्वार्थे एव प्रामाण्यं वर्तते। तज्जैमिनिना न वार्यते। तत्त्वमस्यादिवाक्यानां स्वार्थे यत् प्रामाण्यं वर्तते तत् आम्नायस्य क्रियार्थत्वादित्यादिवचनैः जैमिनिना न वार्यते। किं तर्हि अनधिगतवस्तुपरिच्छेदसाम्य किं तर्हि इति न, कुतः तस्यापि प्रामाण्यं वर्तते, स्वार्थे प्रामाण्यं वर्तते इति चेत् अनधिगतवस्तुपरिच्छेदसाम्यादिति। उभयोरपि इत्युक्ते यथा विधिवाक्यानाम् अनधिगतवस्तुज्ञापनं वर्तते, विधिवाक्यानि अनधिगत अबाधितवस्तूनि ज्ञापयन्ति। अनधिगतम् अबाधितं किञ्चित् साधनं ज्ञापयन्ति विधिवाक्यानि। तथैव ऐकात्म्यवाक्यान्यपि तत्त्वमस्यादिवाक्यान्यपि अनधिगतं वस्तु ज्ञापयन्ति। तस्मात् तत्र यथा विधिवाक्यानां प्रामाण्यं वर्तते तथैव आत्मैक्यबोधकवाक्यानामपि प्रामाण्यं वर्तते एव, निर्दुष्टम् एव।
किन्तु जैमिनेः कः अभिप्रायः इति चेत् विधिप्रकरणे कर्मप्रकरणे यानि भूतार्थविषयकानि वाक्यानि कानिचिदुक्तानि वर्तन्ते, यथा सोरोदीत् इत्यादीनि वाक्यानि, अथवा वायुर्वै क्षेपिष्ठा देवता इत्यादीनि वाक्यानि अर्थवादवाक्यानि, तेषां वाक्यानां स्वार्थे प्रामाण्यं नास्ति इत्येव जैमिनेरभिप्रायः। आत्मैक्यबोधकवाक्यानामपि स्वार्थे प्रामाण्यं नास्ति इति जैमिनेरभिप्रायः नास्ति। किन्तु विधिप्रकरणे यानि वाक्यानि सन्ति, अविधायकानि यानि वाक्यानि सन्ति, विधिप्रकरणे एव पठितानि, अपि च स्वार्थे तेषां किञ्चित् फलम् अपि नास्ति। यथा वायुर्वै क्षेपिष्ठा देवता इति वाक्यं वर्तते, तस्य स्वार्थे किञ्चित् फलं नास्ति। वायुः क्षेपिष्ठा देवता इति ज्ञायते चेत् किञ्चित् फलमस्ति वा? न किञ्चित् फलं तस्य। तस्मात् तादृशानां वाक्यानां येषां स्वार्थे फलं नास्ति, स्वार्थे किञ्चित् प्रयोजनं नास्ति, तादृशानां वाक्यानां क्रियापरत्वम् अवगन्तव्यम्। इत्युक्ते कर्मणि एव तेषां तात्पर्यं वर्तते, न तु स्वार्थे इत्येव जैमिनेरभिप्रायः। तस्मादुच्यते अधिचोदनं य आम्नायः तस्यैव स्यात् क्रियार्थता। अधिचोदनम् इत्युक्ते चोदनम् अधिकृत्य वर्तते इति अधिचोदनम् इत्युक्ते विधिप्रकरणे पठितानां वाक्यानां, विधिप्रकरणे पठितः यः आम्नायः, आम्नायः इत्युक्ते वेदवाक्यं, यद्वेदवाक्यं विधिप्रकरणे पठितं वर्तते, तस्य क्रियार्थता स्यात्। तस्य स्वार्थे प्रामाण्यं नास्ति, तस्य क्रियायामेव तात्पर्यं वर्तते। कर्मद्वारा एव, क्रियाद्वारा एव तस्य तात्पर्यं वर्तते, न तु स्वार्थे इति आम्नायस्य क्रियार्थत्वादित्यस्य वाक्यस्य अभिप्रायः। किन्तु तत्त्वमस्यादिवाक्यानां ब्रूतकर्मार्थता कथं? तत्त्वमस्यादिवाक्यानां कर्मार्थता, क्रियार्थता कथं भवेत् इति ब्रूत। यूयं ब्रूत। इदानीम् अत्र व्याख्यानं पश्यामः। यत् पुनः आम्नायस्य क्रियार्थत्वादित्युक्तं तत्राह यदपि जैमिनीयम् इति किमत्र प्रामाण्यमित्याह यदि हि इति। सिद्धरूपस्य अकर्तुः अभोक्तुः प्रत्यगात्मनः प्रतिपादकवेदान्तवाक्यविचारस्य पृथक् शास्त्रारम्भान्यथानुपपत्तिः इत्यत्र प्रमाणम् इत्यर्थः। जैमिनेः पूर्वपक्षिणा उक्तः अभिप्रायः नास्ति इति कथम् अभ्युपगम्यते इति चेत्, सिद्धरूपस्य
अकर्तुः अभोक्तुः प्रत्यगात्मनः प्रतिपादकवेदान्तवाक्यविचाराय पृथक् शास्त्रारम्भ अन्यथानुपपत्तिः। पृथक् शास्त्रारम्भ अन्यथानुपपत्तिरेव तत्र प्रमाणम्। जैमिनेः तथा अभिप्रायो नास्ति इत्यत्र प्रमाणम्। यदि जैमिनेः अभिप्रायः पूर्वपक्षिणा उक्तः एव तर्हि पृथक् शास्त्रारम्भः वेदान्तवाक्यविचारार्थं पृथक् शास्त्रारम्भः नोपपद्यते, किन्तु पृथक् शास्त्रमारब्धं ततः अवगम्यते जैमिनेः सः अभिप्रायः नास्ति इति। तर्हि आम्नायस्य क्रियार्थत्वादित्यस्य सूत्रस्य कोऽर्थः? एवं सति आम्नायस्य क्रियार्थत्वात् अनर्थक्यमतदर्थानामित्यस्य कः अर्थः इति इत्यत आह अधिचोदनम् इति। तदेव विव्रियते। कर्मप्रकरणे पठितानां सोरोदीत् इत्यादि सिद्धार्थवादवाक्यानाम् अधिचोदनम् इत्यस्य अर्थः कर्मप्रकरणे पठितानाम् इति। अधिचोदनम् इत्युक्ते कर्मप्रकरणे पठितानां वाक्यानां कीदृशानां वाक्यानाम् इति चेत् सोरोदीत् इत्यादि सिद्धार्थवादवाक्यानां। सोरोदीत् इति किञ्चित् वाक्यं वर्तते। इदं वस्तुतः अर्थवादवाक्यं। सोरोदीत् इत्यादि सिद्धार्थवादवाक्यानाम् आनर्थक्यम् अनेन सूत्रेण आशङ्क्य। एतादृशानां वाक्यानाम् आनर्थक्यम् अनेन सूत्रेण आशङ्क्यते। वस्तुतः अनेन सूत्रेण एतेषां वाक्यानामपि आनर्थक्यं न उच्यते, आनर्थक्यम् आशङ्क्यते। इत्युक्ते इदं सूत्रं पूर्वपक्षभूतं वर्तते। आम्नायस्य क्रियार्थत्वाद् अनर्थक्यमतदर्थानामिति वाक्यं तत्र पूर्वपक्षरूपं वर्तते। तत्र सिद्धान्तः अग्रिमं सूत्रं वर्तते। किं तत् इति चेत् विधिना त्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः इति। एतादृशानां वाक्यानां सिद्धार्थबोधकानां वाक्यानां विधिप्रकरणे पठितानां सिद्धार्थवादवाक्यानां विधिना एकवाक्यत्वात् विधिवाक्यैः सह विधिना सह अस्य एकवाक्यत्वं भवति। एकवाक्यत्वेन विधीनां स्तुत्यर्थेन स्युः। एतादृशानि वाक्यानि स्वार्थे प्रमाणानि न भवन्ति। कश्चिद् अरोदीदित्यत्र अस्य वाक्यस्य प्रामाण्यं नास्ति, किन्तु विधिना सह अस्य एकवाक्यत्वं कृत्वा एकवाक्यतां सम्पाद्य विधीनां स्तुत्यर्थत्वम् अस्य वाक्यस्य वर्तते इति। विधिशेषत्वेन सार्थकत्वं तेषां सिद्धान्तितं। तत्र सिद्धान्तः एवं वर्तते, विधिशेषत्वेन तेषां सार्थकत्वं वर्तते इति तस्य जैमिनेः सूत्रस्य अभिप्रायः। तद्वाक्यं तज्जैमिनेः सूत्रम् आत्मैक्यबोधकवाक्यम् अधिकृत्य नास्ति, किन्तु विधिप्रकरणे पठितानां सिद्धार्थवाक्यानां विषये वर्तते। तस्मात् जैमिनेः अभिप्रायः पूर्वपक्षिणा यः उक्तः यदुक्तं तन्नास्ति।
पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति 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 हरि ओम